अथ पितृस्तोत्रम् अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं शर्वान् पितॄं सुदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नभस्तथा द्यावा पृथिवी योऽव्यश्च तथा नमस्यामि कृताञ्जलिः देवीर्षीणां जनित्रीश्च सर्वलोकन्नमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येकहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यः सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिर्धरांस्तथा नमस्यामि सदा सोमं पितरं जगतामहम् अग्निरूपास्तथा देवान् यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वम् एतदशेषतः ये तु तेजसि ये चेते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव ततः ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं शर्वान् पितॄं सुदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नभस्तथा द्यावा पृथिवी योऽव्यश्च तथा नमस्यामि कृताञ्जलिः देवीर्षीणां जनित्रीश्च सर्वलोकन्नमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येकहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यः सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिर्धरांस्तथा नमस्यामि सदा सोमं पितरं जगतामहम् अग्निरूपास्तथा देवान् यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वम् एतदशेषतः ये तु तेजसि ये चेते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव ततः ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानीनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा
सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां मुनीन्द्राणां सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄन् सुदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्नभस्तथा द्यावा पृथिवी योऽव्यश्च तथा नमस्यामि कृताञ्जलिः देवीर्षीणां जनित्रीश्च सर्वलोकन्नमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येकहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यः सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्राह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिर्धरांस्तथा नमस्यामि सदा सोमं पितरं जगतामहम् अग्निरूपास्तथा देवान् यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वम् एतदशेषतः ये तु तेजसि ये चेते सोमसूर्या अग्निमूर्तयः जगत्स्वरूपिणश्चैव ततः ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः।